सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। खानिलाग्न्यब्धरित्र्यन्तं स्रक्फणीवोद्गतं यतः ध्वान्तच्छिदे नमस्तस्मै हरये बुद्धिसाक्षिणे अलब्ध्वातिशयं यस्मात् व्यावृत्तास्तमबाधयः गरीयसे नमस्तस्मा अविद्याग्रन्थिभेदिने। द्वितीयस्य अध्यायस्य सप्तविंशः श्लोकः। न युगपन्नापि क्रमेण उभयथा च एकस्य धर्मिणः ग्राह्यग्राहकत्वम् उपपद्यते इति प्रतिपादयन् आह। अहंकारादयः आत्मधर्माः कुतो न भवन्ति इत्यत्र हेतुः अहंकारादयः ग्राह्याः भवन्ति, ते आत्मनः विषयाः भवन्ति, तस्मात् विषयिणः आत्मनः धर्मा न भवितुमर्हन्ति इति। तत्र यद्यपि ते ग्राह्या भवन्ति तथापि तेषाम् आत्मधर्मत्वं कुतो नाङ्गीकर्तुं शक्यते इति कश्चन चोदयति चेत् तत्रोक्तं सिद्धान्तिना यत्किञ्चित् ग्राह्यं भवति तत् ग्राहकं न भवितुमर्हति इति। यद्ग्राह्यं तद्ग्राहकं न भवितुमर्हति। तत्कुतः इत्येतदिदानीं प्रतिपाद्यमानं वर्तते। न युगपन्नापि क्रमेण उभयथा च धर्मिणः एकस्य धर्मिणः ग्राह्यग्राहकत्वम् उपपद्यते। एकस्यैव धर्मिणः ग्राह्यत्वं ग्राहकत्वं च नोपपद्यते। इति प्रतिज्ञा। तत्र यदि कश्चन वदेत् एकस्यैव आत्मनः एकस्यैव धर्मिणः ग्राह्यत्वं ग्राहकत्वमपि सम्भवति इति, तर्हि सः प्रष्टव्यः यत् एकस्यैवात्मनः ग्राह्यत्वं ग्राहकत्वं च त्वं ब्रवीषि तत् किं युगपद्भवति वा क्रमेण वा इति। एकः एव धर्मी युगपत् ग्राह्यः ग्राहकोऽपि भवति वा अथवा क्रमेण ग्राह्यग्राहको भवति वा इति। क्रमेण इत्युक्ते आदौ ग्राहको भवति तत्परं ग्राह्यो भवति इति वा, अथवा आदौ ग्राह्यो भवति तदनन्तरं ग्राहको भवति इति वा, क्रमेण न तु युगपत्, न तु एकस्मिन्नेव काले इति सः प्रष्टव्यः। युगपद्ग्राह्यो ग्राह्यग्राहको भवति वा अथवा क्रमेण वा इति। तत्र सिद्धान्ती ब्रूते नापि युगपत् नापि क्रमेण उभयथा च एकस्य धर्मिणः ग्राह्यग्राहकत्वं न उपपद्यते। एकस्यैव आत्मनः धर्मिणः ग्राह्यत्वं ग्राहकत्वं च
युगपत् अपि नोपपद्यते क्रमेणापि नोपपद्यते इत्येतत् प्रतिपादयन् आह। द्रष्टृत्वेनोपयुक्तत्वात् तदैव स्यान्न दृश्यता कालान्तरे चेदृश्यत्वं न ह्यद्रष्टृत्कमिष्यते न ह्यद्रष्टृकमिष्यते। यदि युगपद् द्रष्टृदृश्यत्वम् इत्युच्यते तदा कः क्लेशः इत्युक्ते द्रष्टृत्वेन उपयुक्तत्वात् तदैव तस्य दृश्यता न स्यादिति। एकस्मिन्नेव काले एकस्मिन्नेव क्षणे यदा आत्मा द्रष्टृत्वेन उपयुक्तः तदा एव तस्य दृश्यतापि न भवितुमर्हति। द्रष्टृत्वदृश्यत्वयोः व्याघातात् कर्तृकर्म व्याघातात् एकस्मिन्नेव काले यदा सः द्रष्टृत्वेन उपयुक्तो वर्तते द्रष्टृत्वेन स्थितो वर्तते तदैव तस्य दृश्यता न भवितुमर्हति। इति युगपद् ग्राह्यग्राहकत्वं प्रतिषिद्धं भवति। कालान्तरे चेत् कालान्तरे इत्युक्ते क्रमेण यदा द्रष्टा भवति तदा दृश्यो न भवति यदा दृश्यो भवति तदा द्रष्टा न भवति किन्तु कदाचित् द्रष्टा भवति कदाचित् दृश्यो भवति इत्यभिप्रायः। कालान्तरे चेत् तदा किं का क्षतिरित्युक्ते दृश्यत्वं न हि अद्रष्टृकम् इष्यते। यदि क्रमेण द्रष्टृत्वं दृश्यत्वम् इत्युच्यते तदा यदा आत्मा दृश्यं भवति यदा आत्मनः दृश्यत्वं स्यात् तदा तत्र द्रष्टा एव नास्ति खलु। यदा आत्मा दृश्यो भवति तदा आत्मनः द्रष्टृत्वाभावात् तदा द्रष्टा एव न स्यात्। यदि द्रष्टा एव न स्यात् तर्हि कस्य दृश्यं भवेत्? तस्मिन्नेव काले द्रष्टा वर्तते चेत् इदं दृश्यं भवितुमर्हति। यदि द्रष्टा एव नास्ति तर्हि कस्य दृश्यं भवेदात्मा इति दृश्यत्वम् अद्रष्टृकं न इष्यते। अद्रष्टृकं दृश्यत्वं न भवितुमर्हति। तथैव अदृश्यकं द्रष्टृत्वम् अपि न भवितुमर्हति इत्यवगन्तव्यम्। तस्मात् क्रमेण ग्राह्यग्राहकत्वम् इति पक्षोऽपि निरस्तो भवति। तत्र व्याख्यानं चन्द्रिकायां पठामः। ग्राह्यस्य ग्राहकत्वेपि किं युगपदेव ग्राह्यग्राहकभावः किं वा क्रमेण। ग्राह्यस्य ग्राहकत्वे अपि यदि ग्राह्यः एव ग्राहको भवति तथापि एवम् उच्यमाने सति किं युगपदेव ग्राह्यग्राहकभावो भवति किं वा क्रमेण इति प्रश्नः। न तावदाद्यः आद्यः इत्युक्ते युगपदेव ग्राह्यग्राहकभावो न भवति। कुतः? ग्राहकत्वेन परिसमाप्तस्य निरंशस्य तदा एव ग्राह्यत्वेन अवस्थानायोगात्। आत्मा तु निरंशो वर्तते।
निरंशस्य ग्राहकत्वेन परिसमाप्तस्य यदा सः आत्मा ग्राहकत्वेन परिसमाप्तो वर्तते, ग्राहकत्वेन स्थितो वर्तते, तदा एव ग्राह्यत्वेन अवस्थानायोगात्, तदा एव आत्मा ग्राह्यत्वेन स्थातुं नार्हति। नापि क्रमेण तदा ग्राहकाभावादेव ग्राह्यत्वानुपपत्तेः इत्याह। नापि क्रमेणापि ग्राह्यग्राहकत्वं न भवितुमर्हति। कुतः? तदा इत्युक्ते यदा आत्मा ग्राह्यो भवतीति मन्यते तस्मिन् समये ग्राहकाभावात्, तस्मिन् समये ग्राहको नास्ति, आत्मा तु ग्राहको न भवति, अन्यः ग्राहकः नाभ्युपगम्यते इति कृत्वा यदा ग्राह्यो भवति तस्मिन् काले ग्राहकाभावादेव, यदि ग्राहको नास्ति तर्हि कस्य ग्राह्यत्वं, कस्य ग्राह्यो भवेत्? ग्राह्यत्वानुपपत्तेः। ग्राहकाभावे सति ग्राह्यत्वम् अपि न सिद्ध्यति। ग्राहकनिरूपितं भवति ग्राह्यत्वं। यदा ग्राहको नास्ति तदा ग्राह्यत्वं कथं स्यात्? तस्मात् इत्याह। तस्मात् क्रमेणापि आत्मनः ग्राह्यग्राहकत्वं नोपपद्यते इत्याह। न युगपदिति, युगपदपि न भवति। अग्रिमः श्लोकः, तस्य सम्बन्धः। सन्तु कामम् अनात्मधर्माः ममत्वादयः यथोक्तन्यायबलात् अनात्मतया एव च तेषु व्यवहारात्। अहं रूपस्य तु प्रत्यगात्मसम्बन्धितयैव प्रसिद्धेः अहं ब्रह्मास्मि इति श्रुतेश्च अनात्मधर्मत्वम् अयुक्तमिति चेत् तन्न अहं धर्मस्त्वभिन्नश्चेत् अहं ब्रह्मेति वाक्यतः गौरोऽहमित्यनैकान्तो वाक्यं तद्व्यपनेतृ तत्। इदानीं पूर्वपक्षी पुनश्चोदयति। सन्तु कामम् अनात्मधर्माः ममत्वादयः। ममत्वादयः, ममकारादयः, ममकारः, इच्छा, द्वेषः, प्रयत्नः इत्येवमादयः। तत्र पूर्वं किमुक्तमासीत्? तत्र सूक्ष्मशरीरस्य अनात्मत्वसाधनोपक्रमे तत्र द्वाविंशे श्लोके किमुक्तम्? अहं ममत्वयत्नेच्छा नात्मधर्माः कृशत्ववत् इति उक्तमभूत्। तत्र अहं ममत्वयत्नेच्छाः तेषु पूर्वपक्षी ब्रूते अनात्मधर्माः ममत्वादयः सन्तु। अहङ्कारः, अहम् इत्युक्ते अहङ्कारः, ममत्वम् इत्युक्ते ममकारः, यत्नः, इच्छा, एतेषु ममत्वादयः। ममत्वादयः इत्युक्ते अहम् इत्येतद्विहाय अहङ्कारं त्यक्त्वा, अहङ्कारं वर्जयित्वा अन्ये सर्वेपि ममत्वादयः अनात्मधर्माः सन्तु
तेषाम् अनात्मधर्मत्वं पूर्वपक्षिणा अङ्गीक्रियते इदानीं। कुतः? यथोक्तन्यायबलात्, पूर्वोक्तन्यायबलात्। न्यायः द्वाविंशात् श्लोकादारभ्य न्यायः प्रदर्शितः। तन्न्यायबलात् तेषाम् अनात्मत्वम् अङ्गीक्रियताम्, अपि च अनात्मतया एव च तेषु व्यवहारात्, तेषु ममत्वादिषु अनात्मतया एव व्यवहारो भवति। तस्मादपि तेषाम् अनात्मत्वं स्यात्, अङ्गीक्रियताम्, वयम् अङ्गीकुर्मः इति ब्रूते पूर्वपक्षी। किन्तु अहं रूपस्य तु प्रत्यगात्मसम्बन्धितया एव प्रसिद्धेः। अहं रूपः इत्युक्ते अहङ्कारः सदा प्रत्यगात्मसम्बन्धितया एव प्रसिद्धो भवति। सदा अहम् अहम् इति प्रत्यगात्मानमेव वदामः, आत्मानम् एव वदामः इति अहङ्कारस्य अनात्मधर्मत्वं नास्तीति पूर्वपक्षी चोदयति। अन्येषाम् अनात्मधर्मत्वं स्यात्, अनात्मत्वं स्यात्, किन्तु अहङ्कारः अनात्मधर्मो न भवति। कुतः? सदा तस्य आत्मना सह एव तस्य अनुभवो भवति। तस्मात् तस्य आत्मधर्मत्वमेव स्यात्। अपि च अहं ब्रह्मास्मीति श्रुतेश्च, श्रुतावपि अहम् इत्यस्य ब्रह्म इत्यनेन सामानाधिकरण्यं वर्तते। श्रुतौ अहं ब्रह्मास्मि इत्यस्मिन् वाक्ये। तस्मादपि किमभ्युपगम्यते इति चेत्, किं ज्ञायते इति चेत् अहम् इत्येतत् ब्रह्म एव। अहम् इत्येतत् ब्रह्मैव भवति। कुतः? अहं ब्रह्मास्मि इत्यत्र अहम् इत्यस्य ब्रह्मशब्देन सामानाधिकरण्यं वर्तते। इत्युक्ते अहङ्कारः ब्रह्मैव भवति, आत्मा एव भवति, ब्रह्म तु आत्मा एव इति कृत्वा अहङ्कारस्य आत्मधर्मत्वं श्रुतेश्च, श्रुतिप्रमाणतोपि तथैव ज्ञायते। तस्मात् तस्य अनात्मधर्मत्वम् अयुक्तमिति चेत्, तस्मात् तस्य अहङ्कारस्य अनात्मधर्मत्वं यत् प्रागुक्तं सिद्धान्तिना तदयुक्तम् इति पूर्वपक्षी चोदयति। सिद्धान्ति तन्न साधु। अहङ्कारः अपि अनात्मधर्मो न भवति। कुतः? श्लोके अहं धर्मस्त्वभिन्नश्चेत् अहं ब्रह्मेति वाक्यतः। अत्र पूर्वार्धः पूर्वपक्षः, उत्तरार्धः सिद्धान्तः। पूर्वपक्षी चोदयति, तत्र श्लोकं पठामः। अहं धर्मस्त्वभिन्नश्चेत् अहं ब्रह्मेति वाक्यतः गौरोऽहमित्यनैकान्तो वाक्यं तद्व्यपनेत्र तत् इति। तत्र अन्वयः अहं ब्रह्म इति वाक्यतः अहं धर्मः तु अभिन्नः चेत् इति चोद्यम्। तस्य परिहारः गौरः अहम् इति अनैकान्तः। तद्वाक्यं तद्व्यपनेतृ इत्यन्वयः।
भूयोऽपि वदामि अहं ब्रह्म इति वाक्यतः अहं धर्मः तु अभिन्नः चेत् प्रश्नः गौरः अहम् इति अनैकान्तः विरामः तद्वाक्यं तद्व्यपनेतृ विरामः। अत्र चोद्यभागः अहं ब्रह्म इति वाक्यतः अहं ब्रह्मास्मीति वाक्यतः किम् अवगम्यते इति चेत् अहं धर्मः तु अभिन्नः अहम् इति धर्मः अहङ्कारः आत्मनः अभिन्नः इत्युक्ते आत्मनः धर्मः अनात्मधर्मो न भवति आत्मनः भिन्नो न भवति इति चेत् इति चोद्यं। तस्योत्तरं गौरः अहम् इति अनैकान्तः यत् सिद्धान्तिना प्रदर्शितं सिद्धान्तिना यः हेतुः प्रदर्शितः कः हेतुः सामानाधिकरण्यरूपो हेतुः। अत्र हेतुः सामानाधिकरण्यरूपो वर्तते। सः हेतुः कः इति चेत् तत्र अनुमानमित्थं भवति अहङ्कारः आत्मा भिन्नो भवति अहङ्कारः आत्मा भिन्नः कुतः आत्मना सह सामानाधिकरण्यात् आत्मवाचकेन शब्देन सह सामानाधिकरण्यात्। अहम् इत्यस्य शब्दस्य तत्र सामानाधिकरण्यं तु शब्दयोर्भवति पदयोः सामानाधिकरण्यं पदगतः धर्मः। तस्मादेवं वक्तव्यं भवति अहङ्कारः आत्मधर्मः इति प्रतिज्ञा। तत्र हेतुः तद्वाचकयोः पदयोः सामानाधिकरण्यदर्शनात् तद्वाचकयोः पदयोः सामानाधिकरण्यदर्शनात्। तत्र दृष्टान्तः अहं ब्रह्मेति अहं ब्रह्म इतिवत्। कुत्र सामानाधिकरण्यं दृश्यते इति अहं ब्रह्म इत्यत्र सामानाधिकरण्यं दृश्यते। न तत्र दृष्टान्तत्वेन अहं ब्रह्म इति न दृष्टान्तः अन्यद्वक्तव्यं भवति। दृष्टान्तत्वेन सोऽयं देवदत्तः इतिवत् सोऽयं देवदत्तः इतिवत्। सोऽयं देवदत्तः इत्यत्र सः अयम् इत्यनयोः पदयोः सामानाधिकरण्यं वर्तते तस्मात् तयोः अभेदोऽपि वर्तते। तथैव अहङ्कारस्य आत्मना अभेदो वर्तते इत्यायाति। तत्र अहङ्कारः आत्मनः अभिन्नः आत्मा भिन्नः तद्वाचकपदयोः सामानाधिकरण्यात्। दृष्टान्तः सोऽयं देवदत्तः इतिवत् इति वाक्यवत् सोऽयं देवदत्तः इतिवत्। तत्र सामानाधिकरण्यरूपः यः हेतुः पूर्वपक्षिणा उपस्थापितः तस्य व्यभिचारः अत्र प्रदर्श्यते। गौरः अहम् इति अनैकान्तः इति।
अयं हेतुः सामानाधिकरण्यम् इति यः हेतुः प्रदर्शितः सः हेतुः तत्र तस्य हेतोः अनैकान्तिकत्वं वर्तते। कुत्र? गौरोऽहम् इत्यत्र। तत्र हेतुर्वर्तते। गौरः अहम् इत्यत्र हेतुरस्ति, किन्तु साध्यं नास्ति। साध्यं किं? तयोः अभेदः नास्ति। अहम् इत्यस्य गौरः इत्यनेन सह अभेदः नास्ति। कुतः? गौरत्वं तु शरीरगतो धर्मः। गौरत्वम् आत्मनः धर्मो न भवति, अहङ्कारस्यापि धर्मो न भवति। गौरत्वं शरीरगतो धर्मः। तत्र अनयोः सामानाधिकरण्यम् अस्ति चेदपि तयोरभेदो न भवति इति कृत्वा तत्र हेतुर्व्यभिचरति। तस्मात् अनैकान्तिकोऽयं हेतुः। अहं गौरः इति अनैकान्तः। तस्मात् पूर्वपक्षिणा यः हेतुः प्रदर्शितः सः वस्तुतः हेत्वाभासः। अनैकान्तिकत्वम् अथवा सव्यभिचारः, सव्यभिचारित्वम् इति हेत्वाभासत्वं वर्तते। तस्मात् सः हेत्वाभासो भवति। हेत्वाभासेन प्रतिज्ञा साधयितुं न शक्यते, प्रतिज्ञा न सिद्ध्यति। तस्मात् पूर्वपक्षिणा यदुक्तं तन्न साधु। एवं सति श्रुतौ अहं ब्रह्मास्मि इत्यस्य सामानाधिकरण्यस्य श्रुतस्य का गतिः? अहं ब्रह्मास्मीति श्रुतस्य सामानाधिकरण्यस्य का गतिः इति चेत् तत्र सिद्धान्ती ब्रूते तद्वाक्यं तद्व्यपनेतृ इति। तद्वाक्यम् इत्युक्ते अहं ब्रह्मा इति वाक्यं। तद्व्यपनेतृ, तद्व्यपनेतृ इत्युक्ते तस्य अहम् इत्यस्य तस्य अहङ्कारस्य व्यपनेतृ भवति इदं वाक्यं। व्यपनेतृ इत्युक्ते बाधकः इत्यर्थः। अहङ्कारस्य बाधको भवति इदं वाक्यम्। इत्युक्ते अत्र सामानाधिकरण्यं बाधायां वर्तते। बाधसामानाधिकरण्यमिदं वाक्यम् इत्यभिप्रायः। यथा सर्पोऽयं रज्जुः इत्युच्यते। अयं सर्पः रज्जुः इति सामानाधिकरण्यं चेत् तत्र सर्पः बाध्यते। तत्र सर्पः रज्जुः इत्युक्ते वस्तुतः अयं सर्पो नास्ति, वस्तुतः अयं रज्जुरेव, इयं रज्जुरेव इति सर्पस्य बाधो भवति। तस्य सामानाधिकरण्यस्य अभिप्रायः सर्पस्य बाधो वर्तते। सर्पस्य बाधः एव तेन ज्ञाप्यते। तथैव यथा प्रायः वेदान्ते सर्वं खल्विदं ब्रह्मा, सर्वं ब्रह्मा इत्यस्य कोऽभिप्रायः? सर्वं ब्रह्म इत्यस्य अभिप्रायः सर्वं मिथ्या इति। सर्वम् इत्येतन्नास्ति, वस्तुतः तत्र ब्रह्मैवास्ति इत्यभिप्रायः। तदेव बाधसामानाधिकरण्यम् इत्युच्यते। चतुर्विधेषु सामानाधिकरण्येषु मध्ये अयमन्यतमः। इदमन्यतमं सामानाधिकरण्यं। तत्र चतुर्विधं सामानाधिकरण्यमुच्यते खलु। बाधसामानाधिकरण्यं
ಅಧ್ಯಾಸ ಸಾಮಾನಾಧಿಕರಣ್ಯಂ ವಿಶೇಷಣ ವಿಶೇಷ್ಯ ರೂಪಂ ಸಾಮಾನಾಧಿಕರಣ್ಯಂ ಐಕ್ಯ ಸಾಮಾನಾಧಿಕರಣ್ಯಂ ಇತಿ. ಬಾಧಾಧ್ಯಾಸ ವಿಶೇಷಣೈಕ್ಯ ವಿಷಯಂ ನಾಮ್ನೋಶ್ಚತುರ್ಧಾ ಮತಂ ಸಾಮಾನಾಧಿಕರಣ್ಯಮಾದ್ಯಮಿಹನ ವ್ಯರ್ಥೋದ್ಯಮಾಸ್ಯಾಚ್ಯುತಿಃ ಧ್ಯಾನಾದ್ಯಶ್ರವಣಾದನಿತ್ಯಫಲತಾ ದೋಷಾಚ್ಚ ನಾಧ್ಯಾಸಧೀಃ ಸಾ ದೋಷಾಚ್ಚ ನಾಧ್ಯಾಸಧೀಃ ತಾದಾತ್ಮ್ಯಂ ನ ವಿರುದ್ಧಯೋರತಬಲಾತ್ ವಸ್ತ್ವೈಕ್ಯಪಕ್ಷಸ್ಥಿತಿಃ ಇತಿ ಸ್ವರಾಜ್ಯಸಿದ್ಧೌ ವರ್ತತೆ. ತತ್ರ ಚತುರ್ವಿಧಂ ಸಾಮಾನಾಧಿಕರಣ್ಯಮುಕ್ತಂ ವರ್ತತೆ. ಬಾಧಸಾಮಾನಾಧಿಕರಣ್ಯಂ, ಅಧ್ಯಾಸಸಾಮಾನಾಧಿಕರಣ್ಯಂ, ಐಕ್ಯಸಾಮಾನಾಧಿಕರಣ್ಯಂ, ವಿಶೇಷಣವಿಶೇಷ್ಯಸಾಮಾನಾಧಿಕರಣ್ಯಮಿತಿ. ತತ್ರ ತತ್ವಮಸೀತ್ಯತ್ರ ತತ್ರ ಐಕ್ಯಸಾಮಾನಾಧಿಕರಣ್ಯಂ ಇತ್ಯೇತತ್ ಪ್ರತಿಪಾದಿತಂ ವರ್ತತೆ. ಕಿಂತು ಅತ್ರ ಕಯಾಚಿತ್ ತತ್ರ ಬಾಧಸಾಮಾನಾಧಿಕರಣ್ಯಂ ಕುತ್ರೋಕ್ತಮಿತಿ ಚೇತ್ ಸರ್ವಂ ಖಲ್ವಿದಂ ಬ್ರಹ್ಮ ಇತ್ಯತ್ರ ಬಾಧಸಾಮಾನಾಧಿಕರಣ್ಯಂ ಅಸ್ಮಾಭಿರಂಗೀಕ್ರಿಯತೆ. ಸರ್ವಂ ಖಲ್ವಿದಂ ಬ್ರಹ್ಮ, ಸರ್ವಂ ಬ್ರಹ್ಮ ಇತ್ಯತ್ರ ತತ್ರ ಯದಿ ಸರ್ವಂ ಸತ್ಯಂ ಭವತಿ, ಸರ್ವಂ ಇತಿ ಬಹುತ್ವೋಕ್ತಿಃ ಖಲು, ತತ್ರ ಬಹುತ್ವಂ ವರ್ತತೆ, ನ ತು ಐಕ್ಯಂ ನ ತು ಏಕತ್ವಂ. ಸರ್ವಶಬ್ದೇನ ಬಹುತ್ವಂ ಅಭಿಪ್ರೇಯತೆ ಜ್ಞಾಯತೆ. ಕಿಂತು ಬ್ರಹ್ಮ ಏಕಮೇವಾದ್ವಿತೀಯಂ. ಏವಂ ಸತಿ ಸರ್ವಶಬ್ದಸ್ಯ ಬ್ರಹ್ಮಶಬ್ದೇನ ಸಾಮಾನಾಧಿಕರಣ್ಯಂ ಕಥಂ ಭವಿತುಮರ್ಹತಿ ಇತಿ ಚೇತ್ ತತ್ರೋಚ್ಯತೆ ತತ್ರ ತಸ್ಯ ಸಾಮಾನಾಧಿಕರಣ್ಯಸ್ಯ ಅಭಿಪ್ರಾಯಃ ಸರ್ವಂ ಇತ್ಯೇತದ್ ಮಿಥ್ಯಾ, ವಸ್ತುತಃ ಬ್ರಹ್ಮ ಏವ ಸತ್ಯಂ ಇತಿ. ಇದಮೇವ ಬಾಧಸಾಮಾನಾಧಿಕರಣ್ಯಂ. ಅತ್ರಾಪಿ ಅಹಂ ಬ್ರಹ್ಮ ಇತ್ಯತ್ರಾಪಿ ಬಾಧಸಾಮಾನಾಧಿಕರಣ್ಯಂ ಆಚಾರ್ಯೈರಭ್ಯುಪೇಯತೆ. ತತ್ರ ಅಹಂ ಬ್ರಹ್ಮೇತಿ ಯದಾ ಶ್ರೂಯತೆ ತದಾ ತತ್ರ ಅಹಂಕಾರಃ ಬಾಧ್ಯತೆ. ತಸ್ಮಾದಿದಂ ಬಾಧಸಾಮಾನಾಧಿಕರಣ್ಯಂ. ಅಹಂ ಬ್ರಹ್ಮ ಇತ್ಯಸ್ಯ ಅಭಿಪ್ರಾಯಃ ಅಹಂಕಾರಃ ಬ್ರಹ್ಮಣ ಅಭಿನ್ನಃ ಇತಿ ನಾಭಿಪ್ರಾಯಃ. ತತ್ರ ಯದಿ ತತ್ರ ಅನಯಾ ರೀತ್ಯಾ ಐಕ್ಯಂ ಸ್ವೀಕ್ರಿಯತೆ ತದಾ ಕಿಮಾಯಾತಿ ವಾಚ್ಯಾರ್ಥೇನ ಸಹ. ವಸ್ತುತಃ ಅತ್ರ ವಾಚ್ಯಾರ್ಥಂ ವಿವಕ್ಷಿತಂ, ನ ತು ವಾಚ್ಯಾರ್ಥೋ ವಿವಕ್ಷಿತಃ ನ ತು ಲಕ್ಷ್ಯಾರ್ಥಃ. ಅಹಮಿತ್ಯಸ್ಯ ವಾಚ್ಯಾರ್ಥಸ್ಯ ಬ್ರಹ್ಮಶಬ್ದೇನ ಸಾಮಾನಾಧಿಕರಣ್ಯಂ ಸ್ವೀಕ್ರಿಯತೆ ಚೇತ್ ಪೂರ್ವಪಕ್ಷಿಣ ಅಭಿಪ್ರೇತಂ ಸಂಗಚ್ಛತೆ ಸಿದ್ಧ್ಯತಿ. ಕಿಂತು ಯದಿ ವಾಚ್ಯಾರ್ಥಃ ಸ್ವೀಕ್ರಿಯತೆ ಅಹಂ ಶಬ್ದಸ್ಯ ತರ್ಹಿ ತತ್ರ ಸಾಮಾನಾಧಿಕರಣ್ಯಂ ಐಕ್ಯರೂಪಂ ಸಾಮಾನಾಧಿಕರಣ್ಯಂ ನ ಭವಿತುಮರ್ಹತಿ. ತತ್ರ ಬಾಧಸಾಮಾನಾಧಿಕರಣ್ಯಮೇವ ಸ್ವೀಕಾರ್ಯಂ ಇತ್ಯಭಿಪ್ರೇತ್ಯೇದಮುಚ್ಯತೆ. ತತ್ರ ಬಾಧಸಾಮಾನಾಧಿಕರಣ್ಯಾತ್ ತದ್ವಾಕ್ಯಂ ಅಹಂ ಬ್ರಹ್ಮಾಸ್ಮೀತಿ ವಾಕ್ಯಂ ತದ್ವ್ಯಪನೇತೃ. ಅಹಂ ಅಹಂಕಾರಸ್ಯ ವ್ಯಪನೇತೃ ಭವತಿ, ಅಹಂಕಾರಸ್ಯ ಬಾಧಕಂ ಭವತಿ ಇದಂ ವಾಕ್ಯಂ. ಅಹಂಕಾರಃ ಮಿಥ್ಯಾ ವಸ್ತುತಃ ಬ್ರಹ್ಮೈವ ಸತ್ಯಂ. ಅಹಂಕಾರಸ್ಯ ಅಧಿಷ್ಠಾನಭೂತಂ ಬ್ರಹ್ಮೈವ ಸತ್ಯಂ ಇತಿ ಅನೇನ ವಾಕ್ಯೇನ ಪ್ರತಿಪಾದ್ಯತೆ ಇತ್ಯಭಿಪ್ರಾಯಃ. ತಸ್ಮಾತ್ ತತ್ರ ಅಹಂಕಾರಸ್ಯ ಬ್ರಹ್ಮಣ ಅಭೇದೋ ನೋಚ್ಯತೆ ಇತ್ಯೇತತ್
सिद्ध्यति। व्याख्यानम्। ननु अस्तु ममत्वयत्नेच्छादीनाम् अनात्मधर्मत्वम्। पूर्वपक्षी ममत्वयत्नेच्छादीनाम् अनात्मधर्मत्वम् अभ्युपगच्छति, अंगीकरोति। तद्वत् अहं प्रत्ययस्य अनात्मधर्मत्वम् अयुक्तम्। तद्वत् ममत्वादिवत् अहं प्रत्ययस्य अनात्मधर्मत्वमयुक्तम्। कुतः? तस्य आत्मधर्मत्वं युक्तम्। प्रसिद्धेः लोकप्रसिद्धेः यदा अहम् इति वदामः तदा आत्मानम् एव वदामः। आत्मना सह एव अहं प्रत्ययः प्रायो भासते। तस्मात् प्रसिद्धेः तस्य आत्मधर्मत्वं युक्तम्। अपि च अहं ब्रह्मास्मीति विद्यादशायामपि तस्यानुवृत्तेश्च। अहं ब्रह्मास्मीति न केवलम् अविद्यादशायाम् अहम् इत्यस्य आत्मधर्मत्वप्रसिद्धिः, अहमित्यस्य सदा आत्मना एव सम्बन्धो वर्तते अविद्यादशायां, किन्तु विद्यादशायामपि अहं ब्रह्मास्मीति विद्यादशायामपि तस्य अनुवृत्तेः, तस्य इत्युक्ते अहमित्यस्य अनुवृत्तेः, अहम् इत्येतत् आत्मना सह अनुवर्तते। तस्मात् तस्य आत्मधर्मत्वं युक्तम् इति शङ्कते। सन्तु कामम् इति श्लोकेन परिहरति तन्नेति। श्लोकेन अस्य चोद्यस्य परिहारः क्रियते। गौरोऽहम् इति सामानाधिकरण्येऽपि यथा गौरत्वं न आत्मधर्मः। गौरोऽहम् इति सामानाधिकरण्यं वर्तते। गौरशब्दस्य अहमित्यनेन सामानाधिकरण्यं दृश्यते। तथापि गौरत्वम् आत्मधर्मो न भवति, किन्तु गौरत्वं शरीरस्य धर्मत्वेन प्रसिद्धं वर्तते। तथा अहम् आत्मा इति अहं प्रत्ययस्य आत्मसामानाधिकरण्येन प्रसिद्धौ अपि। यदा अहम् आत्मा अहं ब्रह्मा इति वदामः तदा अहं प्रत्ययस्य अहङ्कारस्य आत्मसामानाधिकरण्येन प्रसिद्धौ अपि। यद्यपि अहं प्रत्ययः आत्मसामानाधिकरण्येन प्रसिद्धो वर्तते ज्ञानिनामपि, तथापि न आत्मधर्मत्वं सिद्ध्यति। अहङ्कारस्य आत्मधर्मत्वं न सिद्ध्यति। कुतः? तत्र व्यभिचारो वर्तते। सामानाधिकरण्यमेव अहङ्कारस्य आत्मधर्मत्वे हेतुर्न भवति। कुतः? सामानाधिकरण्यरूपो हेतुः व्यभिचरति। गौरोऽहमित्यत्र व्यभिचरति। तर्हि अहं ब्रह्मास्मीत्यस्य श्रुतेः इत्यस्याः श्रुतेः का गतिरिति चेत् अहं ब्रह्मास्मीति तु सामानाधिकरण्यं बाधायां न पुनस्तदेकत्वविवक्षया इत्यर्थः। अहं ब्रह्मास्मीति सामानाधिकरण्यं बाधायां सामानाधिकरण्यं बाधसामानाधिकरण्यं भवति। न पुनस्तदेकत्वविवक्षया ऐक्यसामानाधिकरण्यं न वर्तते। अत्र यदि अहम् इत्यस्य लक्ष्यार्थः स्वीक्रियते चेत् अस्माभिरपि ऐक्यसामानाधिकरण्यमित्येवोच्यते।
किन्तु अत्र अहमित्यस्य वाच्यार्थं विवक्षित्वा इदमुच्यते बाधसामानाधिकरण्यमिति। अग्रिमः श्लोकः तस्य सम्बन्धः कथं वाक्यं तद्व्यपनेत्र तत् इति उच्यते। योऽयं स्थाणुः पुमानेशः पुंधिया स्थाणुधीरिव ब्रह्मास्मीति धिया शेषा ह्यहं बुद्धिर्निवर्त्यते। वाक्यं तद्व्यपनेत्र तत् इत्युक्तं पूर्वस्मिन् श्लोके तत् कथम् इति पृच्छ्यते। उच्यते तस्योत्तरत्वेन अग्रिमः श्लोकः योऽयं स्थाणुः पुमानेशः। अत्र दृष्टान्तद्वारा बाधसामानाधिकरण्यं प्रदर्श्यते। यः अयं स्थाणुः एषः पुमान् इति। अत्र कश्चन पुरुषः तिष्ठति मध्ये मार्गं मन्दान्धकारे। तदा कश्चन पथिकः अन्यः पथिकः तं तिष्ठन्तं पुरुषम् अयं स्थाणुः इति मन्यते। तिष्ठति पुरुषे तस्य स्थाणुबुद्धिर्भवति, स्थाणुत्वभ्रमो भवति। तदा कश्चन अन्यः पथिकः तं ब्रूते योऽयं स्थाणुः एषः पुमान् इति। यः अयं स्थाणुः सः पुमान् एषः पुमान् इति। अत्र स्थाणुः इत्यस्य पुरुषः इत्यनेन सामानाधिकरण्यं वर्तते। तत् सामानाधिकरण्यं कथं भवितुमर्हति इति चेत् तत्र ऐक्यं न भवितुमर्हति। स्थाणोः पुरुषेण सह ऐक्यं कदाचित् भवति वा इति चेन्न भवति। कुतः इति चेत् तत्र विरोधो वर्तते, ऐक्ये विरोधो वर्तते। स्थाणुत्वपुरुषत्वयोः ऐक्यं कदाचिन्न भवितुमर्हति। तस्मात् तत्र बाधसामानाधिकरण्यं विवक्षितम्। इत्युक्ते यः त्वया स्थाणुत्वेन दृष्टः सः वस्तुतः स्थाणुर्न भवति, वस्तुतः तत्र स्थाणुर्नास्ति इति। स्थाणुः बाध्यते तत्र अधिष्ठानस्य तस्य स्थाणोः अधिष्ठानभूतस्य पुरुषस्य ज्ञापनेन तस्य स्थाणुधीः बाध्यते इति बाधसामानाधिकरण्यमत्र दृश्यते। योऽयं स्थाणुः एषः पुमान् इति। योऽयं स्थाणुः एषः पुमान् इति वाक्येन पुंधिया स्थाणुधीः इव। यथा पुंधिया स्थाणुधीः बाध्यते। अनेन वाक्येन किं क्रियते? पुंधीः पुरुषत्वबुद्धिः उत्पाद्यते। तस्मिन् मध्ये मार्गं स्थिते वस्तुनि पुंधीः पुरुषत्वबुद्धिरुत्पाद्यते। तया पुरुषत्वबुद्ध्या स्थाणुधीः बाध्यते। अयं स्थाणुः इति बुद्धिः बाध्यते। तथैव अहं ब्रह्मास्मीति धिया अशेषा ह्यहं बुद्धिः निवर्तते हि।
निवर्त्यते हि अहं ब्रह्म इति धिया अहं ब्रह्म इत्यनेन वाक्येन ब्रह्मधिया तत्र ब्रह्मधिया अशेषा अहं बुद्धिः निवर्तते। तत्र वर्तमाना अहं बुद्धिः अहंकारः निवर्तते। तत्र अहं त्वं ततः परं न तिष्ठति। ब्रह्मैव एकमेवाद्वितीयं ब्रह्मैव तिष्ठति सत्यत्वेन, न तु अहंकारः। एवं बाधसामानाधिकरण्यं विवक्षितं भवति। तदेवाभिप्रेत्योक्तं वाक्यं तद्व्यपनेत्र तत् इति। व्याख्यानम् अहं ब्रह्मेति सामानाधिकरण्यवाक्यस्य अहं प्रत्यय व्यपनेतृत्वं प्रश्नपूर्वकं दृष्टान्तेन प्रतिपादयति कथं वाक्यमित्यादिना। अहं ब्रह्म इति सामानाधिकरण्यवाक्यस्य इदं सामानाधिकरण्यवाक्यम् अस्य अहं प्रत्यय व्यपनेतृत्वम् अस्य वाक्यस्य अहं प्रत्यय व्यपनेतृत्वं वर्तते। इत्युक्ते अहं प्रत्यय बाधकत्वं वर्तते अस्य वाक्यस्य। तत् प्रश्नपूर्वकं दृष्टान्तेन प्रतिपादयति। तत् प्रश्नपूर्वकं चोद्यपूर्वकं दृष्टान्तेन स्थाणुदृष्टान्तेन प्रतिपादयति कथं वाक्यम् इत्यादिना। कथम् इति प्रश्नपूर्वकं, कथं वाक्यं तद्व्यपनेत्र इति प्रश्नः। तत्पूर्वकम् इदं प्रतिपाद्यते। स्थाणुः पुरुषः इति सामानाधिकरण्यं यथा स्थाणोर्बाधकं। स्थाणुः पुरुषः इति सामानाधिकरण्यं स्थाणोः बाधकं भवति। तथा अहं ब्रह्मास्मीति सामानाधिकरण्यम् अहंकारस्य बाधकम् इत्यर्थः। अत्र स्थापयामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः।